आपण श्रवण करत आहात रेणुका स्तोत्र। श्री गणेशाय नमः। ऐन्द्रादिवन्दितपते वरदेभीष्टकामदे कामदेवर्जितेनन्ते रेणुकेम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सञ्जनादरे उदरे रेणुसञ्जाते रेणुकेम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुकेम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुकेम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्निप्रियाभये विजये वेदविनुते रेणुकेम्ब नमोऽस्तु ते। तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुकेम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु शाम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुकेम्ब नमोऽस्तु ते। यकेशवेश्वरश्चापि सृष्टिस्थित्यन्तकारिणः प्रसादादेव तेनन्ते रेणुकेम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परि पाहीश्वरी न सुभावुके जय लाभ यश प्रदे मुदे स्तुतिरेषास्तु तवाखिलार्थदे। न वाहनं नार्चनपद्धतिं ते जानेन भक्तिं त्वयि मे भवान्तके अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाह्यपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्या स्तोत्रमुत्तमं य पठेत् प्रयतो भक्त्या सर्वान् कामान् स आप्नुयात्।